त्रिदलम् त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वम् शिवार्पणम् त्रिशाकै बिल्वपत्रैश्च अच्चिद्रैः कोमलै शुभै तव पूजाम् करिष्यामि एकबिल्वम् शिवार्पणम् कोटिकन्या महादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरः नक्तं भविष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च विवाहितकृतम् तदा तटाकानि च सन्धानम् शिवार्पणम् अखण्डबिल्वपत्रम् च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वम् शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वम् शिवार्पणम् सालग्रामेषु विप्राणाम् तटाकं दशकोपयोः यज्ञकोटिसहस्रश्च एकबिल्वम् शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतकृतौ कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् बिल्वानाम् दर्शनम् पुण्यम् स्पर्शनम् पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकरथकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनं तथा अनेकजन्मपापानि एकबिल्वम् शिवार्पणम् पुण्यं यापटे शिवसन्निधौ शिवलोकमाप्नोति एकबिल्वम् शिवार्पणम्